श्रीगणेश स्तोत्रम्। नारद उवाच। प्रणम्य शेषादेवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये रथं वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासे फलं लभेत संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यः स्वलिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः। श्रीगणेश स्तोत्रम्। नारद उवाच। प्रणम्य शेषादेवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये रथं वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासे फलं लभेत संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यः स्वलिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः। श्रीगणेश स्तोत्रम्। नारद उवाच। प्रणम्य शेषादेवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये रथं वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासे फलं लभेत संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यः स्वलिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः। श्रीगणेश स्तोत्रम्। नारद उवाच। प्रणम्य शेषादेवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये रथं वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासे फलं लभेत संवत्सरेण सिद्ध्यं च लभते
लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्व लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादत गणेशस्य प्रसादत। श्री गणेश स्तोत्रम्। नारद उवाच प्रणम्य शेषादेवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये रथं वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्व लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादत गणेशस्य प्रसादत। श्री गणेश स्तोत्रम्। नारद उवाच प्रणम्य शेषादेवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये रथं वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्व लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादत गणेशस्य प्रसादत। श्री गणेश स्तोत्रम्। नारद उवाच प्रणम्य शेषादेवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये रथं वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यश्व लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादत गणेशस्य प्रसादत। श्री गणेश स्तोत्रम्। नारद उवाच प्रणम्य शेषादेवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये रथं वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च
दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासे फलं लभेत संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यः लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः। श्री गणेश स्तोत्रम्। नारद उवाच प्रणम्य शीर्षा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये प्रथम वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासे फलं लभेत संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यः लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः। श्री गणेश स्तोत्रम्। नारद उवाच प्रणम्य शीर्षा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये प्रथम वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासे फलं लभेत संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यः लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः। श्री गणेश स्तोत्रम्। नारद उवाच प्रणम्य शीर्षा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्य मायुष्कामार्थसिद्धये प्रथम वक्रतुण्डं च एकदन्तं च द्वितीयकं तृतीयकृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेव च सप्तम विघ्नराजेन्द्रं धूम्रवर्णतटास्तकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिशं दय पठे नर न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासे फलं लभेत संवत्सरेण सिद्ध्यं च लभते नात्र संशय अष्टभ्यो ब्राह्मणेभ्यः लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकटनाशनं गणेश स्तोत्रं संपूर्णम्।